श्री महामृत्युंजय कवच श्री देव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युंजयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामेश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते। लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारे भयं चौराभिचारिणः। इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन। भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः
सर्वा पद्वी निवारणः वारुण्यामर्धनारीशो वायव्यां पातु शंकरः कपर्दी पातु कौबेर्या मेषान्यामीश्वरो वतो ईशानः ससिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकंठः शयने पातु भोजने नीललोहितः गमने त्र्यंबकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयो वतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडा निवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसंध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वा पद्वी निवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरो वतो ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयो वतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडा निवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसंध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य
कवचं मे प्रकाशय। श्री ईश्वर उवाच श्रृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धन। नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारी भयं चौराभिचारिणः। इदं कवचमायुष्य कथितं तव सुन्दरी। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धन। नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया
दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोवतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारि भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयम् जठरं पुष्टिवर्धन नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतो ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोवतो इति ते कथितं दिव्यम् कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारि भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत
तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वगृहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारी भयं चौराभिचारिणः। इदं कवचमायुष्य कथितं तव सुन्दरी। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत। तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु
सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोवतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसंध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतो ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोवतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसंध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः
देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ओम त्र्यंबकं मे शिरः पातु ललाटं मे यजामहे। सुगंधिं पातु हृदयं जठरं पुष्टिवर्धनं। नाभिमुर्वारुकमिव पातु मां पार्वती पतिः। वन्दनादूरुयुग्मं मे पातु वामांगशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जंघायुग्मं च मुक्षीय पातु मां चंद्रशेखरः। मामृताच्च पदद्वंद्वं पातु सर्वेश्वरो हरः। प्रसौमे श्री शिवः पातु नीलकंठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शंभुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शंकरः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं। सर्वरक्षाकरं सर्व गृहपीडानिवारणं। दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते। लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारी भयं चौराभिचारिणः। इदं कवचमायुष्य कथितं तव सुन्दरी। न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन। भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक। मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत। तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान्। मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयम् जठरं पुष्टिवर्धनं। नाभिमुर्वारुकमिव पातु मां पार्वती पतिः। वन्दनादूरुयुग्मं मे पातु वामांगशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जंघायुग्मं च मुक्षीय पातु मां चंद्रशेखरः। मामृताच्च पदद्वंद्वं पातु सर्वेश्वरो हरः। प्रसौमे श्री शिवः पातु नीलकंठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शंभुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शंकरः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः ससिले पाया दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यम् कवचं सर्वकामदं। सर्वरक्षाकरं सर्व
ग्रहपीडा निवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसंध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं
जठरं पुष्टिवर्धनं नाभिमुरुवारुकमिव पातु मां पार्वती पतिः वन्दनादूरुयुग्मं मे पातु वामांगशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जंघायुग्मं च मुक्षीय पातु मां चंद्रशेखरः मामृताच्च पदद्वंद्वं पातु सर्वेश्वरो हरः प्रसौ मे श्री शिवः पातु नीलकंठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शंभुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शंकरः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व गृहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयम् जठरं पुष्टिवर्धनं नाभिमुरुवारुकमिव पातु मां पार्वती पतिः वन्दनादूरुयुग्मं मे पातु वामांगशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जंघायुग्मं च मुक्षीय पातु मां चंद्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्री शिवः पातु नीलकंठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शंभुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शंकरः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यम् कवचं सर्वकामदं सर्वरक्षाकरं सर्व गृहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु
य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूत प्रेत पिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्ध गंधर्व राक्षसाः बालग्रहादि दोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरंजीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामेश्वरोऽवतो ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतो इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व गृहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयम् जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु
दक्षयज्ञ विनाशनः जंघायुग्मं च मुक्षीय पातु मां चंद्रशेखरः मामृता च पदद्वंदं पातु सर्वेश्वरो हरः प्रसौमे श्री शिवः पातु नीलकंठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शंभुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शंकरः कपरदी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धन नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृता च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्री शिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शंभुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शंकरः कपरदी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः ससिले पाया दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्व ग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि
नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन।